हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनस्तकः पिङ्गाक्षो विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनस्तकः पिङ्गाक्षो विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनस्तकः पिङ्गाक्षो विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनस्तकः पिङ्गाक्षो विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनस्तकः पिङ्गाक्षो विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानच्युजनाश्रयः वायुपुत्रो महाबलः
रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानर्जुनजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानर्जुनजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानर्जुनजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानर्जुनजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशेतानि नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्। ॐ हनुमानर्जुनजनाश्रयः वायुपुत्रो महाबलः रामेष्ठः फाल्गुनसखः पिङ्गाक्षोऽमिद्विक्रमः उदधिक्रमणश्चैव
सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रस्य महात्मनः स्वानुकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेत्।